उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्र सुशोभितां जगदम्बां नमस्यामि नित्याम् श्रीपरमेश्वरी उद्यप्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत् प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्र सुशोभितां नमस्यामि नित्याम् श्रीपरमेश्वरीम् उद्यप्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बाम् नमस्यामि नित्याम् श्रीपरमेश्वरी उद्यप्रत्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां सुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां सुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यप्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां सुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्र सुशोभितां जगदम्बां नमस्यामि नित्याम् श्रीपरमेश्वरी उद्यप्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्र सुशोभितां जगदम्बां नमस्यामि नित्याम् श्रीपरमेश्वरीम् उद्यप्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्र सुशोभितां जगदम्बां नमस्यामि नित्याम् श्रीपरमेश्वरी उद्यप्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरी उद्यप्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्र सुशोभितां जगदम्बां नमस्यामि नित्याम् श्रीपरमेश्वरी उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां सुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्र सुशोभितां जगदम्बां नमस्यामि नित्याम् श्रीपरमेश्वरीम् उद्यप्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम् उद्यत्प्रद्योतनिभां जपाकुसुमसन्निभां हरिचन्दनलिप्ताङ्गीं रक्तमाल्यविभूषितां रत्नाभरणभूषाङ्गीं रक्तवस्त्रसुशोभितां जगदम्बां नमस्यामि नित्यां श्रीपरमेश्वरीम्